गणेश पञ्चरत्नम् श्री गणेशाय नमः मुदाकरात्तमोदकं सदा विमुक्तिसाधकम् विलासी विलासिलोकरञ्जकम् अनायकैकनायकं विनाशिते भदैत्यकम् नाशुभाशु नाशक नमा तम विनायक नमा तम विनायक न ते तरातिक नवोदिताक भास्वर न मत्सुरारी निर्जर नाधिकापदुद्धर सुरेश्वर निधीश्वर महेश्वरं तमाश्रये परात्परं निरन्तरं परात्परं निरन्तरम् समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरेतरोदरं वरं वरे भवत्रमक्षरम् कृपाकरं क्षमाकरं मुदाकरं यशस्करम् मनस्कर नमस्कृता नमस्क भास्व नमस्क भास्वर अकिंचनातिमाजनम चिंतनोक्तिभाजनमिपूर्वनंदनम सुरारीगर्वचर्णम प्रपंचनाशभीषण धनंजयादिभूषण कपोलदानवारणं भजे पुराणवारणं भजे पुराणवारणम् नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिना तमेकदन्तमेव तं विचिन्तयामि सन्ततं विचिन्तयामि सन्ततम् महागणेशपञ्चरत्नमादरेण योऽन्वहं प्रगायति प्रभातके हृदि स्मरन् गणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रताम् समाहितायुरष्टभूतिमभ्युपैति सोचिरात् अभ्युपैति सोचिरात् इति श्रीमच्छङ्कराचार्यकृतं गणेशपञ्चरत्नस्तोत्रम् सम्पूर्णम्